हिरण्यवर्णां हरिणीं स्वर्णरथस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमवाहः तामवाहः जातवेदो लक्ष्मीं मनपकामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमत्यां हस्तिनाप्रबोधिनीं श्रियं देवीम् उपास्महे श्रीमादेवीर्जुषतां कां शोष्मितां हिरण्यप्रागारां त्रां ज्वलन्तीं त्रिपतां तर्पयन्तीं बत्मे स्थितां बत्मवर्णां तामिहो भवेयश्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुतारं तां बत्मनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नक्ष्यतां त्वां वृणे आदित्यवर्णे तपसो दजादितो वनस्पतिस्त्वः वृक्षोदतपिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्यादलक्ष्मी उभयतु मां देवशः कीर्तिञ्च मणिनाशः प्रातर्बोधोष्ट्रस्मिन् कीर्तिं वृत्तिं ददातु मे सूक्ष्मीभाषां ज्येष्ठाश्मलक्ष्मीं नाशयाम्यहम् आबोधिसंस्कृतं सर्वान् निर्नुत मे गृहात् गन्धर्वारां दुरार्दक्षां नित्यपुष्टां गरीक्षिणीम् ईश्वरी सर्वभूतानां तामिहो भवेयश्रियं मनसः कामादिकोटिं वाशग सत्यं श्रीमहि वशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्तमेने प्रजाबोधो मयि सम्भव कर्तम श्रियं वाशय मे कुले मातरं पद्ममालिनीम् आभः सृजन्तु स्निग्धानि शिक्लीतवशमे गृहे निस्देवीं मातरः श्रियं वाशय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमवाहः आर्द्रां यष्करिणीं यष्टिं स्वर्णां हेममालिनीं शौर्यां हिरण्मयीं लक्ष्मीं जातवेदोमवाहः नामवाहः जातवेदो लक्ष्मीं मनपकामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यस्कशी प्रयतो भूत्वा जुहुयादाक्ष मन्वहं श्रियपञ्चाक्षरं च श्रीकां सततं जपेत् बत्मनाने बत्मवुत्मभत्रे बत्मप्रिये बत्मदलाय दाक्षी विश्वप्रिये विष्णुमनोकूले द्वत्पादबत्मं मयि सन्निधस्त्वः बत्मनाने बत्मूरो बत्माक्षी बत्मशम्भवे तन्मे भजसि बत्माक्षि येन सौख्यं लभायहम् अश्वदायी कोदायी धनदायी महाधने धनमे जुसुतां देवी सर्वकामांश देहि मे पुत्रपौत्राणां धान्यं हस्त्यात्वादिकवेरतं प्रजानां भवसि माता आयुष्मन्दं करोतु मां धनमक्तिर्धनं वायुर्धनं सूर्योधनं वशुगो धनमित्रो बृहस्पतिर्वरुणं धनमस्तु ते वैदेह्यः सोमं बिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न समादश्रयं न शोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा
सरसिजनिलये सरोजहस्ते धवलधरां शुकन्दमाल्ये शोभे भगवति हरिवल्लभे मनोज्ञे तिरुभुवनभूधिकरी प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णुप्रियसखीं देवीं नामां यश्रुतवल्लभाम् ॐ महालक्ष्मीश विद्महे विष्णुपत्नीश धीमहि तन्नो लक्ष्मीः प्रचोदयात् ऋणरोगादिदारिद्र्यभाषुदपंपृतवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा श्रीवक्ष्यमायुष्यमारोग्य मा विदा शोभना महीयते धनं धान्यं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः।